శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ పొడుస్తూ భానుడు పొన్న పువ్వు ఛాయ పొన్న పువ్వు మీద పొగడ పువ్వు ఛాయ పొడుస్తూ భానుడు పొన్న పువ్వు ఛాయ పొన్న పువ్వు మీద పొగడ పువ్వు ఛాయ శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ ఉదయిస్తు భానుడు పుల్లి పువ్వు ఛాయ పుల్లి పువ్వు మీద ఉగ్రంపు పొడి ఛాయ ఉదయిస్తు భానుడు ఉల్లి పువ్వు ఛాయ ఉల్లి పువ్వు మీద ఉగ్రంపు పొడి ఛాయ శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ గడి ఎక్కి భానుడు కంబ పువ్వు ఛాయ కంబ పువ్వు మీద కాకారి పూఛాయ కడి ఎక్కి భానుడు కంబ పువ్వు ఛాయ కంబ పువ్వు మీద కాకారి పూఛాయ శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ జామెక్కి భానుడు జాజి పువ్వు ఛాయ జాజి పువ్వు మీద సంపంగి పూఛాయ జామిక్కి భానుడు జాజి పువ్వు ఛాయ జాజి పువ్వు మీద సంపంగి పూఛాయ శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ మధ్యాహ్న భానుడు మల్లె పువ్వు ఛాయ మల్లె పువ్వు మీద మంకెన్న పూఛాయ మధ్యాహ్న భానుడు మల్లె పువ్వు ఛాయ మల్లె పువ్వు మీద మంకెన్న పూఛాయ శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ మూడు జాముల భానుడు ములగ పువ్వు ఛాయ ములగ పువ్వు మీద ముత్యంపు పొడి ఛాయ మూడు జాముల భానుడు ములగ పువ్వు ఛాయ ములగ పువ్వు మీద ముత్యంపు పొడి ఛాయ శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ అస్తమాన భానుడు ఆవ పువ్వు ఛాయ ఆవ పువ్వు మీద అద్దంపు పొడి ఛాయ అస్తమాన భానుడు ఆవ పువ్వు ఛాయ ఆవ పువ్వు మీద అద్దంపు పొడి ఛాయ శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ వాలుతూ భానుడు వంగ పువ్వు ఛాయ వంగ పువ్వు మీద వజ్రంపు పొడి ఛాయ వాలుతూ భానుడు వంగ పువ్వు ఛాయ వంగ పువ్వు మీద వజ్రంపు పొడి ఛాయ శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ గుంకుతూ భానుడు గుమ్మడి పూఛాయ గుమ్మడి పూ మీద కుంకపు పొడి ఛాయ గుంకుతూ భానుడు గుమ్మడి పూఛాయ గుమ్మడి పూ మీద కుంకపు పొడి ఛాయ శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ
अस्य श्री सूर्यसहस्रनामस्तोत्रस्य वेदव्यास ऋषिः अनुष्टुप् छन्दः सविता देवता सर्वाभीष्टसिद्ध्यर्थे जपे विनियोगः। विश्वविद्विश्वजित्कर्ता विश्वात्मा विश्वतोमुखः विश्वेश्वरो विश्वयोनिर्नियतात्मा जितेन्द्रियः कालाश्रयः कालकर्ता कालः कालनाशनः महायोगी महासिद्धिर्महात्मा सुमहाबलः प्रभुर्विभुर्भूतनाथो भूतात्मा भुवनेश्वरः भूतभव्यो भावितात्मा भूतान्तःकरणं शिवः शरण्यः कमलानन्दो नन्दनो नन्दवर्धनः वरेण्यो वरदो योगी सुसंयुक्तः प्रकाशकः प्राप्तयानः परप्राणः भूतात्मा प्रयतः प्रियः नयः सहस्रपाचाधुर्दिव्यकुण्डलमण्डितः अव्यङ्गधारी धीरात्मा सविता वायुवाहनः समाहितमतिर्दाता विधाता कृतमङ्गलः कपर्दी कल्पपाद्रुद्रः सुमना धर्मवत्सलः समायुक्तो विमुक्तात्मा कृतात्मा कृतिनां वरः अविचिन्त्य वपुः श्रेष्ठो महायोगी महेश्वरः कान्तः कामारिरादित्यो नियतात्मा निराकुलः कामः कारुणिकः कर्ता कमलाकरबोधनः सप्तसप्तिरचिन्त्यात्मा महाकारुणिकोत्तमः सञ्जीवनो जीवनाथो जयो जीवो जगत्पतिः अयुक्तो विश्वनिलयः संविभागी वृषध्वजः वृषाकपिः कल्पकर्ता कल्पान्तकरणो रविः एकचक्ररथो मौनी सुरथो रथिनां वरः सक्रोधनो रश्मिमाली तेजो राशिर्विभावसुः दिव्यकृद्दिनकृद्देवो देवदेवो दिवस्पतिः दीननाथो हरो होता दिव्यबाहुर्दिवाकरः यज्ञो यज्ञपतिः पूषा स्वर्णरेताः परावरः परापरज्ञस्तरणि रंसुमाली मनोहरः प्राज्ञः प्राज्ञपतिः सूर्यः सविता विष्णुरंसुमान् सदा गतिर्गन्धवहो विहितो विधिरासुगः पतङ्गः पतगस्तानुर्विहङ्गो विहगो वरः हरियस्वो हरितास्वश्च हरिदस्वो जगत्प्रियः त्रयम्बकः सर्वदमनो भावितात्माभिषग्वरः आलोककृल्लोकनाथो लोकालोकनमस्कृतः कालः कल्पान्तको वह्निस्तपनः सम्प्रतापनः विलोचनो विरूपाक्षः सहस्राक्षः पुरन्दरः सहस्ररश्मिर्मिहिरो विविधाम्बरभूषणः खगः प्रतर्दनो धन्यो हयगो वाग्विशारदः श्रीमानसिशिरो वाग्मी श्रीपतिः श्रीनिकेतनः श्रीकण्ठः श्रीधरः श्रीमान् श्रीनिवासः
निवासो वसुप्रदः कामचारी महामायो महोग्रो विदितामयः तीर्थक्रियावान् सुनयो विभक्तो भक्तवत्सलः कीर्तिः कीर्तिकरो नित्यः कुण्डलीकवचीरथी हिरण्यरेताः सप्ताश्वः प्रयतात्मा परन्तपः बुद्धिमान् मरश्रेष्ठो रोचिष्णुः पाकशासनः समुद्रो धनदो धाता मान्धाता कस्मलापहः तमोघ्नो द्वान्तः वह्निर्होतान्तः करणो गुहः पशुमान् प्रयतानन्दो भूते सह श्रीमताम्बरः नित्योदितो नित्यरथः सुरेशः सुरपूजितः अजितो विजितो जेता जङ्गमस्थावरात्मकः जीवानन्दो नित्यगामी विजेता विजयप्रदः पर्जन्योऽग्निः स्थितिस्तेयः स्थविरोध निरञ्जनः प्रद्योतनोरधारूढः सर्वलोकप्रकाशकः ध्रुवो मेषी महावीर्यो हंसः संसारतारकः सृष्टिकर्ता क्रियाहेतुर्मार्तण्डो मरुतां पतिः मरुत्वान् दहनस्त्वष्टा भगो भर्गोर्यमाकपिः वरुणेशो जगन्नाथः कृतकृत्यः सुलोचनः विवस्वान् भानुमान् कार्यः कारणस्तेजसां निधिः असङ्गकामी तिग्मांसुर्धर्मांसुर्दीप्तिदीधितिः सहस्रदीधितिर्ब्रध्नः सहस्रांसुर्दिवाकरः गभस्तिमान् दीधितिमान् स्रग्वी मणिकुलद्युतिः भास्करः सुरकार्यज्ञः सर्वज्ञस्तीक्ष्णदीधितिः सुरज्येष्ठः सुरपतिर्बहुज्ञो वचसां पतिः तेजोनिधिर्बृहत्तेजा बृहत्कीर्ति बृहस्पतिः अहिमानोर्जितो धीमा नामुक्तः कीर्तिवर्धनः महावैद्यो गणपतिर्धनेशो गणनायकः तीव्रप्रतापनस्तापी तापनो विश्वतापनः कार्तस्वरो ऋषिकेशः पद्मानन्दोऽतिनन्दितः पद्मनाभो मृताहारः स्थितिमान् केतुमान्नभः अनाद्यन्तोच्युतो विश्वो विश्वामित्रो घृणिर्विराट् आमुक्तकवचो वाग्मी कञ्चुकी विश्वभावनः अनिमित्तगतिः श्रेष्ठः शरण्यः सर्वतोमुखः विगाही वेणुरसः समायुक्तः समाक्रतुः धर्मकेतुर्धर्मरतिः संहर्ता संयमो यमः प्रणतार्तिहरो वायुः सिद्धकार्यो जनेश्वरः नभो विगाहनः सत्यः सवितात्मा मनोहरः हारी हरिर्हरो वायुर्ऋतुः कालानलद्युतिः सुखसेव्यो महातेजा जगतामेककारणम् महेन्द्रो विष्णुतः स्तोत्रं स्तुतिहेतुः प्रभाकरः सहस्रकर आयुष्मान् अरोषः सुखदः सुखी व्याधिः सुखदः सौख्यं कल्याणः कलताम्बरः आरोग्यकारणं सिद्धिर्वृद्धिर्बृहस्पतिः हिरण्यरेतारोग्यं विद्वान् ब्रध्नो बुधो
सर्वसहः सर्वशत्रुविनाशनः प्रांसुर्विद्योतनोद्योतः सहस्रकिरणः कृती केयूरीभूषणोद्भासी भासितो भासनो नलः शरण्यार्तिहरो होता खद्योतः खगसत्तमः सर्वद्योतो भवद्योतः सर्वद्युतिकरो मतः कल्याणः कल्याणकरः कल्यः कल्यकरः कविः कल्याणकृत् कल्यवपुः सर्वकल्याणभाजनं शान्तिप्रियः प्रसन्नात्मा प्रशान्तः प्रशमप्रियः उदारकर्मा सुनयः सुवर्चा वर्चसोज्ज्वलः वर्चस्वी वर्चसामीस त्रैलोक्येशो वसानुगः तेजस्वी सुयसा वर्ष्मी वर्णाध्यक्षो बलिप्रियः यशस्वी तेजो निलयस्तेजस्वी प्रकृतिस्थितः आकाशगः शीघ्रगति रासुगो गतिमान् खगः गोपतिर्ग्रहदेवेशो गोमानेकः प्रभञ्जनः जनिता प्रजनो जीवो दीपः सर्वप्रकाशकः सर्वसाक्षी योगनित्यो नभस्वानसुरान्तकः रक्षोघ्नो विघ्नशमनः किरीटी सुमनः प्रियः मरीचिमाली सुमतिः कृताभिज्ञविशेषकः शिष्टाचारः शुभाचारः स्वचाराचारतत्परः मन्दारो माठरो वेणुः क्षुधापः क्ष्मापतिर्गुरुः सुविशिष्टो विशिष्टात्मा विधेयो ज्ञानशोभनः महाश्वेतः प्रियो ज्ञेयः सामगो मोक्षदायकः सर्ववेदप्रगीतात्मा सर्ववेदलयो महान् वेदमूर्तिश्चतुर्वेदो वेदभृद्वेदपारगः क्रियावानसितो जिष्णुर्वरीयांसुर्वरप्रदः व्रतचारी व्रतधरो लोकबन्धुरलङ्कृतः अलङ्काराक्षरो वेद्यो विद्यावान् विदिताशयः आकारो भूषणो भूष्यो भूष्णुर्भुवनपूजितः चक्रपाणिर्ध्वजधरः सुरेशो लोकवत्सलः वाग्मिपतिर्महाबाहुः प्रकृतिर्विकृतिर्गुणः अन्धकारापहः श्रेष्ठो युगावर्तो युगादिकृत् अप्रमेयः सदा योगी निरहङ्कार ईश्वरः शुभप्रदः शुभशास्ता शुभकर्मा शुभप्रदः सत्यवान् श्रुतिमानुच्चैर्नकारो वृद्धिदो नलः जलभृद्बलदो बन्धुर्मतिमान् बलिनां वरः अनङ्गो नागराजेन्द्रः पद्मयो निर्गणेश्वरः संवत्सर ऋतुर्नेता कालचक्रप्रवर्तकः पद्मेक्षणः पद्मयोनिः प्रभावानमरः प्रभुः सुमूर्तिः सुमतिः सोमो गोविन्दो जगदादिजः पीतवासाः कृष्णवासा दिग्वासास्त्विन्द्रियातिगः अतीन्द्रियोऽनेकरूपः स्कन्दः परपुरञ्जयः शक्तिमान् जलधृग्भास्वान् मोक्षहेतुरयो निजः सर्वदर्शी जितादर्शो दुःस्वप्नाशुभनाशनः माङ्गल्यकर्ता तरणिर्
वेगवान् कस्मलापहः स्पष्टाक्षरो महामन्त्रो विशाखो यजनप्रियः विश्वकर्मा महाशक्तिर्द्युतिरीशो विहङ्गमः विचक्षणो दक्ष इन्द्रः प्रत्यूषः प्रियदर्शनः अखिन्नो वेदनिलयो वेदविद्विदिताशयः प्रभाकरोचितरिपुः सुजनो ऋणसारथिः कुनासी सुरतः स्कन्दो महितोऽभिमतो गुरुः ग्रहराजो ग्रहनक्षत्रमण्डलः भास्करः सततानन्दो नन्दनो नरवाहनः मङ्गलोऽथ मङ्गलवान् माङ्गल्यो मङ्गलावहः मङ्गल्यचारुचरितः शीर्णः सर्वव्रतो व्रती चतुर्मुखः पद्ममाली पूतात्मा प्रणतार्तिः अकिञ्चनः सतामीशो निर्गुणो गुणवान् शुचिः सम्पूर्णः पुण्डरीकाक्षो विधेयो योगतत्परः सहस्रांशुः क्रतुमतिः सर्वज्ञः सुमतिः सुवाक् सुवाहनो माल्यदामा कृताहारो हरिप्रियः ब्रह्मा प्रचेतः प्रतितः प्रयतात्मा स्थिरात्मकः शतविन्दुः शतमुखो गरीयाननलप्रभः धीरो महत्तरो विप्रः पुराणपुरुषोत्तमः विद्याराजाधिराजो हि विद्यावान् भूतिदः स्थितः अनिर्देश्य वपुः श्रीमान् विपाप्मा बहुमङ्गलः स्वस्तितः सुरदः स्वर्णो मोक्षदो बलिकेतनः निर्द्वन्द्वो द्वन्द्वः स्वर्गः सर्वगः सम्प्रकाशकः दयालुः सूक्ष्मदीक्षान्तिः क्षेमा क्षेमस्थितिप्रियः भूधरो भूपतिर्वक्ता पवित्रात्मा त्रिलोचनः महावराहः प्रियकृत् धाता भोक्ता भयप्रदः चक्रवर्ती धृतिकरः सम्पूर्णोऽधमहेश्वरः चतुर्वेदधरो चिन्त्यो विनिन्द्यो विविधासनः विचित्ररथ एकाकी सप्तशक्तिः परात्परः सर्वोदधिस्थितिकरः स्थितिस्थेयः स्थितिप्रियः निष्कलः पुष्कलो विभुर् वसुमान् वासवप्रियः पशुमान् वासवस्वामी वसुधामा वसुप्रदः बलवान् ज्ञानवांस्तत्त्वा मोङ्कारस्त्रिषु संस्थितः सङ्कल्पयो निर्दिनकृद् भगवान् कारणापहः नीलकण्ठो धनाध्यक्षश्च चतुर्वेद प्रियं वदः वषट्कारोद्गाता होता स्वाहाकारो हुताहुतिः जनार्दनो जनानन्दो नरो नारायणोऽम्बुदः सन्देहनाशनो वायुर्धन्वी सुरनमस्कृतः विग्रही विमलो विन्दुर्विशोको विमलद्युतिः द्युतिमान् द्योतनो विद्युत् विद्यावान् विदितो बली घर्मदो हिमदो हासः कृष्णवर्त्मा सुताजितः सावित्री भावितो राजा विश्वामित्रो घृणिर्विराट् सप्तार्चिः सप्ततुरगः सप्तलोकनमस्कृतः सम्पूर्णोऽथ जगन्नाथः सुमनाः शोभ
जनप्रियः सर्वात्मा सर्वकृत्सृष्टिः सप्तिमान् सप्तमी प्रियः सुमेधा मेधिको मेध्यो मेधावी मधुसूदनः अंगिरः पतिः कालज्ञो धूमकेतुः सुकेतनः सुखी सुखप्रदः सौख्यः कान्तिः कान्तिप्रियो मुनिः सन्तापनः सन्तपनः आतपस्तपसां पतिः उमापतिः सहस्रांशुः प्रियकारी प्रियङ्करः प्रीतिर्विमन्युरम्भोतः खञ्जनो जगतां पतिः जगत्पिता प्रीतमनाः सर्वः कर्मो गुहोचलः सर्वगो जगदानन्दो जगन्नेता सुरारिहा श्रेयः श्रेयस्करो ज्यायान् महानुत्तम उद्भवः उत्तमो मेरुमेयोध धरणो धरणीधरः धराध्यक्षो धर्मराजो धर्माधर्मप्रवर्तकः रथाध्यक्षो रथगति स्तरुणस्तनितो नलः उत्तरोऽनुत्तरस्तापि अवाक्पतिरपां पतिः पुण्यसङ्कीर्तनः पुण्यो हेतुर्लोकत्रयाश्रयः स्वर्भानुर्विगतानन्दो विशिष्टोत्कृष्टकर्मकृत् व्याधिप्रणाशनः क्षेमः शूरः सर्वजिताम्बरः एकरथो रथाधीशः पिता शनैश्चरस्य हि वैवस्वतः गुरुर्मृत्युर्धर्मनित्यो महाव्रतः प्रलम्बहारसञ्चारी प्रद्योतो द्योतितानलः सन्तापहृत्परो मन्त्रो मन्त्रमूर्तिर्महाबलः श्रेष्ठात्मा सुप्रियः शम्भुर्मरुतामीश्वरेश्वरः संसारगतिविच्छेता संसारार्णवतारकः सप्तजिह्वाः सहस्रार्ची रत्नगर्भोपराजितः धर्मकेतुरमेयात्मा धर्माधर्मवरप्रदः लोकसाक्षी लोकगुरुर्लोके सश्चण्डवाहनः धर्मयूपो यूपवृक्षो धनुष्पाणिर्धनुर्धनः पिनाकदृग्महोत्साहो महामायो महासनः वीरः शक्तिमतां श्रेष्ठः सर्वशस्त्रभृतां वरः ज्ञानगम्यो दुराराध्यो लोहिताङ्गो विवर्धनः खगोन्धो धर्मदो नित्यो धर्मकृच्चित्रविक्रमः भगवानात्मवान् मन्त्र त्र्यक्षरो नीललोहितः एकोनेकस्त्रयीकालः सविता समितिञ्जयः सार्ज्ञधन्वानलो भीमः सर्वप्रहरणायुधः सुकर्मा परमेष्टि च नाकपाले दिवि स्थितः वदान्यो वासुकिर्वैद्य आत्रेयोधपराक्रमः द्वापरः परमोदारः परमो ब्रह्मचर्यवान् उदीच्य वेशो मुकुटी पद्महस्तो हिमांशुभृत् सितः प्रसन्नवदनः पद्मोदरनिभाननः सायं दिवा दिव्यवपुर निर्देश्यो महालयः महारथो महानीसः शेषः सत्वरजस्तमः धृतातपत्रप्रतिमो विमर्शी निर्णयः स्थितः अहिंसकः शुद्धमतिर्द्वितीयो विवर्धनः
शुभ्रः शोभनः सुप्रभावनः सुप्रभावः सुप्रतापः सुनेत्रो दिग्विदिक्पतिः राज्ञी प्रियः शब्दकरो ग्रहे षष्टि मिरापहः सैम्यके रिपुर्देवो वरदो वरनायकः चतुर्भुजो महायोगी योगीश्वरपतिस्तथा अनादिरूपो दितिजो रत्नकान्तिः प्रभामयः जगत्प्रदीपो विस्तीर्णो महाविस्तीर्णमण्डलः रथस्वर्ण शरीरधृक् निरालम्बो गगनगो धर्मकर्म प्रभावकृत् धर्मात्मा कर्मणां साक्षी प्रत्यक्षः परमेश्वरः मेरुसेवी सुमेधावी मेरुरक्षाकरो महान् आधारभूतो रतिमां स्थता च धनधान्यकृत् पापसन्तापहर्ता च मनोवाञ्छितदायकः रोगहर्ता राज्यदायी रमणीय गुणोनृणी कालत्रयानन्तरूपो मुनिवृन्दनमस्कृतः सन्ध्यारागकरः सिद्धः सन्ध्यावन्दनवन्दितः साम्राज्यदाननिरतः समाराधनतोषवान् भक्तदुःखक्षयकरो भवसागरतारकः भयापहर्ता भगवान् न प्रमेयपराक्रमः मनुस्वामी मनुपतिर्मान्यो मन्वन्तराधिपः इति श्रीभविष्यपुराणे सप्तमकल्पे श्रीभगवत्सूर्यस्य सहस्रनामस्तोत्रं सम्पूर्णम्।